गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम्
गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम् गुरुं शुद्धोपासनमन्दिरं सुरचनं सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणं सेवामयं जीवनम् निष्ठा निर्भयता सुकष्टसहनं धैर्यं क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणं वन्दे प्रतापी गुरुम्
गुरुम् शुद्धोपासनमन्दिरम् सुरचनम् सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणम् सेवामयम् जीवनम् निष्ठा निर्भयता सुकष्टसहनम् धैर्यम् क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणम् वन्दे प्रतापी गुरुम् शुद्धोपासनमन्दिरम् सुरचनम् सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणम् सेवामयम् जीवनम् निष्ठा निर्भयता सुकष्टसहनम् धैर्यम् क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणम् वन्दे प्रतापी गुरुम् शुद्धोपासनमन्दिरम् सुरचनम् सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणम् सेवामयम् जीवनम् निष्ठा निर्भयता सुकष्टसहनम् धैर्यम् क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणम् वन्दे प्रतापी गुरुम् शुद्धोपासनमन्दिरम् सुरचनम् सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणम् सेवामयम् जीवनम् निष्ठा निर्भयता सुकष्टसहनम् धैर्यम् क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणम् वन्दे प्रतापी गुरुम् शुद्धोपासनमन्दिरम् सुरचनम् सिद्धान्तरक्षापरम् संस्थास्थापनदिव्यकार्यकरणम् सेवामयम् जीवनम् निष्ठा निर्भयता सुकष्टसहनम् धैर्यम् क्षमाधारणम् शास्त्रीयज्ञपुरुषदासचरणम् वन्दे प्रतापी गुरुम्